सर्वेषां स्वागतम्। कृष्णो रक्षतु मां चराचर गुरुः कृष्णं नमस्याम्यहं कृष्णे नामर शत्रवो विनिहताः कृष्णाय तस्मै नमः कृष्णादेव समुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहं कृष्णे भक्तिरचञ्चलास्तु भगवन् हे कृष्ण तुभ्यं नमः प्रपन्न पारिजाताय तोत्र वेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृततुहे नमः वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। Punaswagatam. We have just started this 25th sloka. We'll continue with that. Gita Shivakumar Bhagini. Bhishma Drona Pramukhataha. Subhashini Bhagini. Aam Bhagini. भीष्म द्रोण प्रमुखतः सर्वेषां च महीक्षिताम् सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् उवाच पार्थ पश्यैतान् उवाच ओके उवाच पार्थ पश्येतान् समवेतान् कुरुनिति समवेतान् कुरुनिति समवेतान् कुरुनिति। धन्यवादः उत्तमम्। या दिस महाप्राणास आफ्टर सम प्रैक्टिस विल कम विदाउट एनी डिफिकल्टी इनिशियली ओनली देयर विल बी डिफिकल्टी आफ्टरवर्ड्स इट विल कम इजीली इट विल कम। अस्तु महोदय। पवित्रा भगिनी भीष्म द्रोण प्रमुखतः सर्वेषां च महीक्षिताम् भीष्म द्रोण प्रमुखतः सर्वेषां च महीक्षिताम् वन्स अगेन भीष्म द्रोण प्रमुखतः सर्वेषां च महीक्षिताम् शीताम् उवाच पार्थ पश्यैतान् समवेतान् कुरुनिति उवाच पार्थ पश्यैतान् समवेतान् कुरुनिति उवाच पार्थ पश्यैतान् समवेतान् कुरुनिति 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 कुरुनिति। Partha, this is Mahaprana, that also should be pronounced with stress. Okay. Uvacha Partha Pashyaitan Samavetan Kuruniti. Partha. Partha. Tha, tha. Partha. No, it should be pronounced in more stress you should give. It should be distinct from ta. It is heard as ta. It is partha. Partha. Yes, like that. Okay. A little bit of practice will give you pronounce like this. Okay. Dhanyavaadaha. Okay. Satya Prakash Nivarti Mahodaya. Bhishma Drona Pramukhataha Sarvesham Cha Mahikshitam Uvacha Partha Pashyaitan समवेतान् कुरुनिति। कलामणि भगिनी भीष्म द्रोण प्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरुनिति। यत् भीष्म द्रोण प्रमुखतः
भीष्म द्रोण प्रमुखतः भीष्म भीष्म महाप्राण भीष्म द्रोण प्रमुखतः यस यस प्रमुखतः इफ यू प्रैक्टिस इट विल कम इजीली ओके धन्यवादः धन्यवादः थैंक यू कलामणि भगिनी भीष्म द्रोण प्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरुनिति भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरुनिति No, these Mahapranas are not pronounced correctly. Bhishma Drona. All you should put more stress here. Bhishma Drona, like that. Okay, Prabhu. You can practice that. It will come with practice, it will come. No problem, it will come. Okay. Thank you, Prabhu. Dhanyavadaha. Okay. Radha Gopi Bhagini. Bhishma Drona Pramukhataha Sarvesham Cha Mahikshitam उवाच पार्थ पश्यैतान् समवेतान् कुरुनिति भीष्म द्रोण प्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरुनिति धन्यवादः अत्युत्तमं वेरी गुड वेरी गुड विल मेक मोर द नेक्स्ट श्लोक शैलजा भगिनी तत्रापश्यत् स्थितान् पार्थः तत्र पश्यत् स्थितान् पार्थः नाउ यू वुड कंबाइन दिस यू टेल इट विदाउट एनी स्टॉप हियर तत्रापश्यत् स्थितान् पार्थः यस यू कैन प्रैक्टिस दिस पितृनथ पितामहान् नोट पितृनथ पितामहान् करेक्ट वन्स अगेन पितृनथ पितामहान् यस आचार्यान् वन्स अगेन आचार्यान् मातुलान् आचार्या मातुलान् आचार्यान् मातुलान् भ्रातृन् आचार्यान् मातुलान् भ्रातृन् मातुलान् भ्रातृन् पुत्रान् पौत्रान् पुत्रान् पौत्रान् सखीं तथा पुत्रान् पौत्रान्
आचार्यान् मातुलान् भ्रातृन् आचार्यान् मातुलान् भ्रातृन् पुत्रान् पौत्रान् सखींस्तथा पुत्रान् पौत्रान् सखींस्तदा यस ओके धन्यवाद मधुसूदन राव महोदय तत्रापश्यत् स्थितान् पार्थः पितृनाथ पितामहान् पितृनथ पितामहान् आचार्यान् मातुलान् भ्रातृन् यस आचार्यान् मातुलान् भ्रातृन् पुत्रान् पौत्रान् सखींस्तथा यस धन्यवादः धन्यवादः ललिता श्रीधरन् भगिनी तत्रापश्यत् स्थितान् पार्थः पितृनथ पितामहान् आचार्यान् मातुलान् भ्रातृन् पुत्रान् पौत्रान् सखींस्तथा गुड वेरी गुड धन्यवादः तत्रापश्यत् स्थितान् पार्थः पितृनथ पितामहान् स्थितान् तत्रापश्यत् स्थितान् पार्थः पितृनथ पितामहान् गुड आचार्यान् मातुलान् भ्रातृन् पुत्रान् पौत्रान् सखींस्तथा आचार्यान् मातुलान् भ्रातृन् पुत्रान् पौत्रान् सखींस्तथा गुड धन्यवादः मिलचंद धन्यवाद रत्नमाला भगिनी तत्रापश्यत् स्थितान् पार्थः पितृनथ पितामहान् आचार्यान् मातुलान् भ्रातृन् पुत्रान् पौत्रान् सखींस्तथा Here, pitrinatha, you should, this is a dirka,
Once again, good. Chant once again. Tatra tatra pashyat sthitan parthah pitranath pitamahan acharyan matulan bhatran putran pautran sakhinstatha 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 sakhim. Here it is sakhim niswar sakhinstatha. Yes, here bhatran eh? Bhatran bhatran bra bra bhatran bra ha bhatran. Yes, bhatran. Okay, bhatran bhatran. Dhanyavada ka dhanyavada. Sriram tatra pasyat sthidan parthah pitranath pitamahan acharyan matulan bhatran putran pautran sakhim tatham tatas pasyat sthidan parthah putran pautran sakhim tatha पितृनाथ पितामहान पितृनाथ पितामहान आचार्य मातुलान भ्रातृन पुत्रान प्रौत्रान सखी तथा. यस दिस महाप्राणा यू चैंटेड वेल बट हियर तत्रा पश्य सो दीर्घ यू शुड नोट एंड यू शुड चैंट इट विद तत्रा पश्य. ओके धन्यवाद धन्यवाद. विल मूव टू द नेक्स्ट श्लोक. रेवती भगिनी शश्वशुरान सुहृदश्चैव स्वशुरान शुकुरश्चैव स्वशुरान शुकुरश्चैव सुहृदश्चैव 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 स्वशुरान सुहृदशैव चैव सुहृदश्चैव चैव. ओके स्वशुरान सुहृदशैव सुहृदश्चैव सुहृदशैव चैव सुहृदश्चैव. ओके स्वशुरान सुहृदशैव सेनयोरुभयोरपि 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 महाप्राणा सेनयोरुभयोरपि. यस तान् समीक्ष स कौन्तेयः तान् समीक्षय सय समीक्ष समीक्ष समीक्षय तान् समीक्ष्य स कौन्तेयः तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धून् अवस्थितान् सर्वान् बन्धून् अवस्थितान् सर्वान् बन्धून् अवस्थितान्. ओके धन्यवादः. गो टु प्रैक्टिस दिस इच्छा. दिस इज अ compound letter with half of ksha and vya, so you have to pronounce it iksha. How to pronounce this, sir? Samiksha. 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 Iksha. Okay. Samiksha. Jyoti R. Shetty Bagini.
श्वशुरान सुहृदश्चैव श्वशुरान सुहृदश्चैव श्वशुरान सुहृदश्चैव सुहृद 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 सुहृदश्चैव सुहृद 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 श्वशुरान सुहृदश्चैव श्वशुरान सुहृदश्चैव इस यू हैव टू प्रैक्टिस दिस सुहृदश्चैव बिकॉज़ योर्स इज कमिंग स्लाइटली डिफरेंट सेनयोरुभयोरपि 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 तान् समीक्ष्य स कौन्तेयः तान् समीक्ष्य स कौन्तेयः तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् सर्वान् बन्धूनवस्थितान् सर्वान् बन्धूनवस्थितान् इन् अण्ड् बा आर् टुगेदर् सर्वान् बन्धूनवस्थितान् सर्वान् बन्धूनवस्थितान् यस् हियर् दिस् ना इस् फुल् ना बट् दिस् नास् आर् हाफ् ना धन्यवादः धन्यवादः एम अनुराधा भगिनी श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् धन्यवादः श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् वृन्दा भगिनी श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् धन्यवादः गच्छन्तु कार्तिक् महोदय श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्षय स कौन्तेयः सर्वान् बन्धूनवस्थितान् तान् समीक्ष्य तान् समीक्ष्य तान् समीक्षय स कौन्तेयः नो देयर् इस् नो रा या फर्दर् तान् समीक्ष्य ओन्ली तान् समीक्ष्य तान् समीक्ष्य स कौन्तेयः ओके तान् समीक्ष्य स कौन्तेयः ओके ऐ विल् रिपीट् वन्स् अगेन् यस् तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् बन्धूनवस्थितान् सर्वान् बन्धूनवस्थितान् यस् धन्यवादः धन्यवादः ओके सर्वान् बन्धून् भुवनेश्वरी भगिनि कृपया परया विष्टः कृपया परया विष्टः कृपया परया विष्टः विषीदन्निदमप्रवीत् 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 विषीदन्निदमब्रवीत् ह्रस्व
सो विशीदन्निदम अप्रवीत अच्छा विशीदन्निदम अप्रवीत यू आर स्टिल बिलोंगिंग टू दीर्घ विशीदन्निदम अप्रवीत विशीदन्निदम अप्रवीत अर्जुन उवाच अर्जुन उवाच दृष्ट्वे मम स्वजनं कृष्ण दृष्ट्वे मम स्वजनं कृष्ण दृष्ट्वे मम स्वजनं कृष्ण युयुत्सुं समुपस्थितं युयुत्सुं समुपस्थितं युयुत्सुं सुं समुपस्थितं स्थितं स्थितं यस युयुत्सुं समुपस्थितं धन्यवाद धन्यवाद ज्ञानदीपा भगिनी कृपया परया विष्टः कृपया परया विष्टः वन्स अगेन कृपया परया विष्टः विशीदन्निदम् अब्रवीत् विशीदन्तनिदम् अब्रवीत् विशीदन्निदम् अब्रवीत् विशीदन्निदम् अब्रवीत् टु नास द डबल नाइजर सो विशीदन्निदम् अब्रवीत् विशीदन्निदम् अब्रवीत् धन्यवाद अर्जुन उवाच अर्जुन उवाच अर्जुन उवाच दृष्ट्वे मम स्वजनं कृष्ण दृष्ट्वे मम स्वजनं कृष्ण दृष्ट्वे मम स्वजनं कृष्ण युयुत्सुं समुपस्थितं युयुत्सुं समुपस्थितं युयुत्सुं समुपस्थितं गुड धन्यवादः धन्यवाद चंटेड कोमला रघुनाथ भगिनी कृपया परया विष्टः विशीदन्निदम् अब्रवीत् नागपद्मजा भगिनी कृपया परया विष्टः विशीदन्निदम् अब्रवीत् Once again कृपया परया विष्टः विशीदन्निदम् अब्रवीत् अर्जुन उवाच दृष्ट्वे मम स्वजनं कृष्ण युयुत्सुं समुपस्थितम् अर्जुन उवाच दृष्ट्वे मम स्वजनं कृष्ण युयुत्सुं समुपस्थितम् अर्जुन उवाच दृष्ट्वे मम सजनं कृष्ण युयुत्सुं समुपस्थितम् धन्यवाद वेल चैंटेड निर्मला बालसुब्रमण्यन भगिनी कृपया परया विष्टः विशीदन्निदम् अब्रवीत् अर्जुन उवाच दृष्ट्वे मम स्वजनं कृष्ण युयुत्सुं समुपस्थितम् कृपया परया विष्ठ विशीदनिदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितम् yes All letters written here you must pronounce as such only. No. Samupastitam. Yes. Dhanyavadaka. We can practice this. Yes. Yes, sir.
Yes, sir. Lalita Sitaraman Bhagini. Kripaya Paraya Vishtaha Vishidannidama Praveet Arjuna Uvacha Drishtvemam Swajanam Krishna Yuyotsum Samupasthitam. Kripaya Paraya Vishto Vishtaha Vishidannidav अब्रवीत कृपया परया विष्टः विशीदन दन्निदप्रवीत दमप्रवीत दमप्रवीत कड़ियो अर्जुन उवाच दृष्टेवं स्वजनं कृष्णा युयुत्सम. Now, you should stop here, pause here. Trishtve mam swajanam krishna yuyotsum samupasthitam. Drishtevam swajanam. Drishtvemam. Drishtvemam. Drishtvemam swajanam krishna yuyutsum samupasthitam. Yuyotsum samupasthitam. Yuyutsum samupasthitam. Yes. Yes. Dhanyavadaha. You can practice this. By practice, it will come easily. Okay. Yeah, I will just chant these slokas, what we consider today. Bhishma drona pramukhataha sarveshancham akikshitam uvacha partha pasyaitan samavetan kuruniti tatra pasyat sthitan parthah pitrinath pitamahan acharyan matulan bhratrin putran pautran sakhim tatha shvashuran suhridaschaiva senayor ubhayorapi tan samiksha sakaunteyaka sarvan bandhuna vasthitan कृपया परया विष्टः विशीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितम् समापयामः. ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. Om Shanti Shanti Shanti. नमस्ते महोदय. नमस्ते. धन्यवाद महोदय. धन्यवाद. धन्यवाद.